यान्ति ब्रह्म सनातनम् नायं लोकोऽस्तस्य यज्ञस्य कूतो अन्यः पुरुषत्तम् एवं बहुविधा यज्ञा यज्ञावितता ब्राह्मणो मुखे कर्म जानन् जन्मविद्धिः तान् सर्वानेवं ज्ञात्वा विमोक्ष्यसे श्रेयान्द्र यमयाज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थज्ञाने परिसमाप्यते तद्विद्धिः प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिन अस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानपल्लवेनैव वृजिनं संतरिष्यसि यथैधांसि शमिद्धो अग्निः भस्मसात् कुरुते अर्जुनः ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत् स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धा वा लभ्यते ज्ञानं तत्परः शन्यन्ते यन्तेन्द्रियः ज्ञानं लब्ध्वा शान्तिं चिरेणाधिगच्छति अज्ञश्च श्रद्धध्यानश्च संशयात्मा विनश्यते नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगशन्यस्तकर्माणं ज्ञानसंच्छिन्नं शनयवम् आत्मवन्तम्।